गायत्र्यादिषु गायत्र्यादिषु एवम् अपि वर्णतत्त्वन्यासः स्यादित्याशयेन विकल्पः। वर्णतत्त्वन्यासे गायत्र्याः चतुर्विंशति किं तत्त्वार्थवर्णात्मिका इति गायत्र्याः ध्यानश्लोके वर्तते। तत्त्वार्थवर्णात्मिका तत्त्वानां वर्णतत्त्वानां न्यासः स्यात् इत्याशयेन विकल्पः। वर्णतत्त्वानां तत्र तकार सकार विकार तुकार विकार रवा रवाकारः इति एकैकस्य वर्णस्य पृथिव्यादिपञ्चतत्त्वानाम् आहत्य चतुर्विंशतितत्त्वानाम् एव तत्र वर्णन्यासः स्यात् इति आशयेन विकल्पः। तो तर्हि एव अत्र येभ्यः पञ्चविंशतितत्त्वपक्षः अपसिद्धान्त इति कृत्वा असत्कृतम्। यतोहि अयं साङ्ख्यानां सिद्धान्तः किं स्वामिनः? एवम् एवं व्यवहारशेषतया यथा तथा प्रकृतिभेदादि न इत्यादि केषाञ्चित् मन्त्राणाम् इति योगः तत्त्वयोगः। तत्त्वयोगः तत्त्वानां वर्णेभ्यः संयोगः। पंचाक्षरे नकार मकार शिकार वाकार याकार पृथ्वी तेजो वायु आकाश इत्यनेन संयोगः भवति। अर्थात सोऽपि तत्तत्मन्त्रोचितो योगावसरे कार्यम् इति गम्यते। तेन च अयं प्रयोगः। वर्णतत्त्वानि मूलाधारादि आषोडशान्तं व्यवस्थितानि संकल्प्य क्रमेण वर्णैः संहृत्य आमृतम् आश्रावयेदिति संहृत्य अमृतम् आश्रावयेदिति। तो पृथिवीमारभ्य मूलाधारे वंशं शंसम् इत्यादि आरभ्य अलक्ष इति भ्रूमध्यपर्यन्तं सहस्रारे विंशतिवार आदिक्षान्त विंशतिवारम् उच्चारिते सति तदनन्तरम् अमृतस्य आश्रावणं भवति। आदिशब्देन देहशुद्ध्यादि ग्रहणं। तत्र देहशुद्धि इति समयितुके न्यासादिविधौ अस्य नाम अन्तरमातृका न्यास इति तन्त्रान्तरे प्रसिद्धम्। कर्णोपैतैः अव्यक्तमहदहङ्कृति भूतानि इति अनयोः अन्यतरेण देहं संहृत्य सृजेते। तो तत् विपरीतक्रमेण तत् महत् अव्यक्त अव्यक्तात् महत् महतो अहङ्कार अहङ्कारात् पंचतन्मात्राणि पंचतन्मात्राणां काठिन्येन पंच अन्तःकरणं ज्ञानेन्द्रियाणि कर्मेन्द्रियाणि पंचतन्मात्रा पंचमहाभूतानि इति क्रमेण किं कुर्यात् देहं सृजेत। संहृत्य देहं सृजेत तदनन्तरं देहम् उत्पादयेत्। अग्रे पठितुं शक्यते। जी स्वामिनः। अस्य प्रयोगक्रमदीपिका स्वामिनः। जी। सृजेदिति देहं संहृत्य प्रजेत् इति संहारन्यासेन प्राणायामसहितेन वा संहारः तथा सर्गन्यासेन सर्ग इति। तत्र प्रणवेन परतत्त्वेन वा तत्त्वावस्थां विभाव्य प्रणवेन विचिकीर्षुर्घनीभूत इत्युभयं संभाव्य प्रकृतितत्त्वेन प्रकृतितत्त्वम् उत्पाद्य पुनः प्रणवषट्केन इच्छादिसत्त्वादित्रयाद् त्रय त्रय त्रयद्विकं पुनः प्रणवत्रयेण माया तत्शक्ति तद्दृगता पूर्वाभिव्यक्तिं च विधाय महदादि तत्त्वमन्त्रैः तत्सर्गं विभाव्य पञ्चीकरणं भावयेत्। सैव वैष्णवादि पाठेषु अपि समानम् एतत् इति। अष्टम जातम न जातम। जी सर्गात् देहं संहृत्य सृजेत। मूलम् आरभ्य सहस्रारपर्यन्तानां वर्णानाम् अन्योन्यस्मिन् प्रविलापने कृते सति तदनन्तरं पञ्चमहाभूतानां महद अव्यक्त अहङ्कार इति क्रमेण अर्थात् अहङ्कार महत् और अव्यक्त इति क्रमेण प्रविलापनं कृते सति तदनन्तरम् अहङ्कार महत् अव्यक्त महत् अहङ्कार पञ्चतन्मात्राणि इत्यादि क्रमेण शरीरम् उत्पादयेत्। दिव्यं शरीरम् उत्पादयेत्। तदनन्तरं प्रणवेन परतत्वेन वा तत्र प्रणवः परतत्वं तस्य अविधेययोः अविनाभावात् प्रणवेन परतत्वेन वा तत्त्वावस्थां विभाव्य प्रणवेन विचिकीर्षुर्घनो भूता
इत्युभयं संभाव्य विचिकीर्षुर्घनीभूत इत्युभयं संभाव्य प्रकृतितत्वेन प्रकृतितत्वम् उत्पाद्य पुनः प्रणव षट्केन इच्छादिसत्वाद्वयं पुनः प्रणवषट्केन ओम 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 इति षड्वारं प्रणवम् उच्चार्य तदनन्तरं त्रिवारं प्रणवम् उच्चार्य माया तत्शक्तिगत अपूर्व अभिव्यक्तिञ्च विधाय महदादितत्वं तत्त्वमन्त्रैः तत्सर्गं विभाव्य पञ्चीकरणं भावयेत्। तत्र आदौ एव पञ्चीकरणं साक्षात् न भवति, तदनन्तरम् एवं पञ्चीकरणं भावित। शैव वैष्णवादिपीठेषु अपि समानमेतत्। पाठे पञ्चीकरणं वैष्णवानामपि पाठः भवति। एक भगवताचार्य प्रणीतं केनचित् तत्र यदि वेदान्तपरिभाषा पठिता स्यात् तत्र पञ्चीकरणं भगवताचार्य प्रणीतं पञ्चीकरणं भवति। तत्र अस्मदादीनां पाठात् किञ्चित् भेदः वर्तते। तत्र अकारः विष्णुर्भवति। जी पञ्चीकृत पञ्चीकरणं भगवताचार्य पञ्चीकरणं भवति। मन्ये अत्र वैष्णवादिपाठ इत्यनेन भगवताचार्य प्रणीतं पञ्चीकरणम् अभिप्रेतम्। मूले जी अस्य प्रत्येदं विवरणे किं स्वामीचरण विवरणं नहीं, आदौ मूलं पठ्यताम्। यद् लिखितं सत्त्वं रज इति स बिन्दुर्भवति त्रिधा, तत्र मूले अर्थात् पठ्यताम्। नैव स्वामीचरण षट्पञ्चाशत्तमस्य किञ्चिदस्ति विवरणम्। अष्टपञ्चाशत्तम जी जी सप्तपञ्चाशत्तम सत्त्वं रजस्तम इति सम्प्रोक्ताश्च त्रयो गुणास्तस्याः तत्सम्बन्धात् विकृतैर्भेदत्रितयैस्ततं जगत् सकलम्। तस्या इति मूलकारणभूतायाः प्रकृतिरित्यर्थः। तस्याः त्रिगुणात्मकत्वे प्रमाणम् आह तत्सम्बन्धादिति ततं व्याप्तम्। एतावत्पर्यन्तम् आसु। मूले सत्त्वं रज इति स बिन्दुर्भवति त्रिधा इति प्रागुद्दिष्ट त्रिभेदा विधानम्। तस्या इति परप्रकृतिग्रहणम् इत्याह मूलकारणभूतायाः त्रिधा तस्य बिन्दुः त्रिधा विभजति। नैवं विकृताया महदादेरेव इति भावः। केवलं तत्र महदादेरेव एवं विकृतायाः महदादेरेव एवं न भवति, किन्तु मूले यस्य एकवारं विवरणम् और मूलं पठ्यताम्। सत्त्वं रजस्तम इति सम्प्रोक्ताश्च त्रयो गुणास्तस्याः तत्सम्बन्धात् विकृतैर्भेदत्रितयैस्ततं जगत् सकलम्। सकल अत्र ये विवरण ये प्रयोगक्रम दीर्घायां कश्चित् प्रमादपाठः वर्तते। सत्त्वं रज इति स बिन्दुर्भवति, अर्थात् सत्त्वं रजः तम इति स बिन्दुर्भवति। कथम्? जी तर्हि तु बिन्दुर्भवति त्रिधा इति पाठः श्लिष्टतरः भविष्यति। प्राबुद्दिष्ट त्रिभेदा विधानं यस्याः इति परप्रकृतिग्रहणम् इत्याह मूलकारणभूताया इति नैवं विकृताया महदादेरेव इति भावः। मूले तत्सम्बन्धादिति गुणविकाराणां प्रागुक्तं महदादि अखिलविकारेषु एव अंतर्विभाग तया अनुगति कथनम्। गुणविकाराणां सत्वरजतम इत्यादीनां तत्सम्बन्धः तदन्वयः भेदत्रितयैः इति शान्तघोरमूढादिलक्षणैरनेकैर्विधैः शान्तघोर सत्व रज तम इत्यादीनां तत्तत् लक्षणैः अनेकविधैः अर्थैः अभिधाय अभिप्रायान्तरम् आह तस्याः त्रिगुणात्मकत्वम् इति। जी तस्याः मूलकारणभूतायाः परप्रकृतेः
त्रिगुणात्मकत्वं कस्य मूलकारणभूतायाः परप्रकृते त्रिगुणात्मकत्वं जी 59तमः पठ्यते न्यासयोग जी विशेषांश्च जी देवाश्च श्रुतयः स्वराः समुरतो लोकाः स वै स्वानराः कालाः शक्तियुतत्रिवर्गसहितास्तिस्रस्तथा वृत्तयः नाड्योऽन्यच्च जगत्त्रयेऽत्र नियतं यद्वस्तु सम्बध्य तद् विश्वेषां स्थितये चरन्त्यविरतं सूर्येन्दुवैश्वानराः तदेव प्रपञ्चयति न्यासयोगविशेषाश्च प्रणवादिषु कामनानुरूपेण दर्शयन् देवा इति वृत्तयो जग जाग्रद जाग्रदाद्या याजनाद्या वा नाड्यो योगस्थानभूता हाससम्ना चित्रा वज्रा वज्राख्याः प्रसिद्धा वा न्यासयोगादिकं मण्डलत्रयोपेतम् एव कार्यम् इत्याह सम्बध्य इत्यादिना चरन्ति नाभ्यादिस्थिताः सम्भूय ऊर्ध्वं गच्छन्ति परमानन्दं भक्षयन्ति च इत्यर्थः न्यासयोग विशेषांश्चेति न्यासयोगान् वक्ष्यमाणान् वक्ष्यमाणन्यासः इति प्रणवादिषु तो प्रणवादिषु न्यासयोगेषु अपि एवमेव ऊहनीयम् प्रणवहृल्लेखयोः श्रीबीजादीनां च ग्रहणम् चकारेण समुच्चयार्थं प्रणव हृल्लेखा श्री इत्यादि अग्रे येषु अस्मिन् ग्रन्थे ये केचन बीजाक्षराणि यानि कानि बीजाक्षराणि प्रोक्तानि तासामपि ग्रहणं भवति न्यासस्य पृथक्त्वे त्रैपुरगायत्र्यादीनामपि त्र्यंशशालिनां ग्रहणम् तो त्र्यंश इति यत् पुरा प्रोक्तं वह्नि सूर्य और अग्नि चंद्र एतेषां त्रयात्मकत्वात् त्रैपुर गायत्र्यादीनाम् अत्र त्रैपुर गायत्री इत्यनेन त्रैपुरमन्त्रस्य त्र्यक्षरी इत्यादीनां यद्वा गायत्री त्रिपदा गायत्र्याणां यद्वा त्रैपुर गायत्र्यादीनां त्रैपुर गायत्री यदि त्रिप्रकारा भवति प्रातःकाले भवति गायत्री द्वितीय चतुर्विधा भवति त्रैपुर गायत्री प्रातःकाले भवति त्रिपुरादेवी वाग्भवेश्वरी धीमहि तन्नो मुक्तिः प्रचोदयात् तन्नः मुक्तिः प्रचोदयात् मध्याह्ने भवति त्रिपुरादेवी कामेश्वरी धीमहि तन्न प्रचोदयात् सायाह्ने भवति शक्तिपूजयिषु तन्नमृता प्रचोदयात् पुरीयसन्ध्यायाः गायत्री भवति त्रिपुरादेवी धीमहि वाग्भवेश्वरी धीमहि तन्नो मुक्तिः भवति त्रिपुरादेवी धीमहि कामेश्वरी धीमहि तन्नः कृष्णा प्रचोदयात् तन्नः शक्ति प्रचोदयात् त्रिपुरादेवी कामेश्वरी धीमहि तन्नः शक्ति प्रचोदयात् एवं चतुर्विधा गायत्री भवति तो अत्र त्रैपुर गायत्री इति पदेन उभयथापि ग्रहीतुं शक्यते त्र्यंशशालिनां ग्रहणं कामनानुरूपेण इति स्वेच्छया अन्यतम कतिपय समस्त अनुष्ठानमुक्तम् कामनया तत्र सूर्य विमर्श इत्यस्य धर्मार्थ काम इत्यादिषु इत्यादीनां तत्तत् मण्डलानां सम्बन्धात् कामनानुरूपेण त्र्यंशेषु कश्चित् अन्यतमस्य त्रयाणां वा यद्वा व्युत्क्रमेण वा यथा रोचते स्वेच्छया अन्यतमकतिपयसमस्तानुष्ठानं मुक्तं यद्वा देवदेवादि तत्तदर्थवशीकरणं कामनया तदनुसारेण इति दर्शयन्निति प्रपञ्चयति इत्यतः सम्बन्धः देवा ब्रह्मविष्णुरुद्राः सूर्यवायुअग्नयो वा तत्र वैकल्पिकेन स्वरा अनुदात्तोनुदात्तस्वरिताः मरुतः प्राणालयः आवहादयो वा वैश्वानरा अम्बयो गार्हपत्यादयः कालाभूतादयः शक्तय इच्छाद्या उत्साह प्रभुमन्त्रशक्तयो वा प्रसिद्धा वा इति विवरणं पिङ्गला ईशा सुषुम्ना वा इत्यर्थः त्रित्रिः सम्बन्धात् अन्यत्र इति त्रिदोषत्रिलिङ्गादिग्रहणं त्रिदोष अपवादपित्त त्रिलिङ्गादिग्रहणं स्त्रीपुंनपुंसक इत्यादि ओम स्त्री नपुंसक तत्संबंधेति कारणानुगत गम्य इत्यर्थः लोकानां स्थितय
सूर्योदयादि अभावे विश्वाक्षयः स्यादिति भावः। चरन् च विरतम् इति। तो ये अविरतम ये येषां गतिर्भवति त्रिस्त्रीणां नो चेत् सूर्योदयादि अभावे किं व्यवहारोच्छेदः जगतः स्थितिः एव न स्यात्। नश्येत जनस्थितिः ये तत्त्वविज्ञाकारिकायां किं वर्तते? जी नश् नश्येत जनस्थितिः। जनस्थितिः जगदान्ध्यं स्यात्, कस्यापि स्थितिः न स्यात्। प्रसिद्धमण्डलाकारेण उदयादिकम् उक्तम्। सूर्येन्दुवैश्वानरा रजःसत्त्वतमोऽभिमानिनः इति। मण्डल वयोपीतमिति मण्डलत्रयोमीतयोगः अयमेव प्रयोगः। सूर्यमणिगला अमृतमण्डलाय नमः इति नाभिपद्मे विन्यस्य ब्रह्मवेदानुदात्त प्राणभूर्लोकगार्हपत्यभूतेच्छा धर्म पिङ्गला पिङ्गलौ पिङ्गलावात अन्यतम कतिपय समस्ततया तत्र विन्यस्य सम्पूज्य मूलाधारोत्थित चिदग्निशिखया सहोत्तरोत्तर संहारक्रमेण षोडशान्तस्थान्यात् अमृतमण्डलान्तरावेश्य अमृतम् आश्रावयेत् इति। चरन्ति इति चरगतिभक्षणयोः इति धातुः परमानन्दम् इति यदुक्तं मां षोडशान्तस्थितम् अमृतमयम् इति। स्पष्टम्। जय स्वामी। तस्य प्रयोगः एवं भवति नाभिपदमे अम् इति सूर्यमण्डलाय नमः इत्यादिवत्। तो तद्वद् ओम् इति हृदयमण्डले, मम् इति आज्ञाचक्रे एवं अन्यत्रापि ऊहः भवति, स्वयम् ऊहनीयम्। एवं तावद् अग्निसूर्यादिदेवताविषये तत्त्वानि उक्तानि। इदानीं शिवविष्णुआदिविषये तत्त्वानि वक्तुम् आरभते। ननु सर्वमन्त्रसमानत्वेन इति नाग्निसूर्यादि मन्त्रप्राधान्येन इति भावः। साक्षात् अनभिधानाद् इयान् प्रश्नः सम्भवति। ये सर्वमंत्र समानत्वेन, ननु सर्वमंत्र समानत्वेन अग्निसूर्यादि मंत्र प्राधान्येन तन्न भवति, न अग्निसूर्यादि मंत्र प्राधान्येन इति भावः। साक्षात् अनभिधानात् यान् प्रश्नः सम्भवति। यदि अत्र अनभिधानं यत् किमपि न ब्रूयात् तर्हि एव एवं प्रश्नः सम्भवति। तो अत्र अग्निसूर्यादि मंत्र प्राधान्येन यदि तत्र मंत्र नाम अकार उकार मकारेण पूरा प्रोक्तम्, तत्र एवं अनभिधान अभिधाने सति एवं विधा प्रश्नः न सम्भवति। ईदृशः प्रश्नः सर्वमंत्र समानत्वेन। सत्यमुक्तानीति च वक्तुर्वचनं शृणु इति। सत्यमुक्तानि इति वक्तुर्वचनं शृणु इति च चिन्मात्र ज्योतिः शब्दाभ्यां चिन्मात्रम् अधिष्ठानं तदैव स्वपरावभासकतया ज्योतिः साक्षी भवति। अनाहतत्वम् अप्याहति असंगः। असंग आकार अव्याहतिः अनाहतत्वम् अनाहतत्वम् अत्र परिभाष्यते। अव्याहतिः यत्र हननं न भवति, यथा दुन्दुभि इत्यादीनां नो दुन्दुभ्याय च अनन्याय च दुन्दुभि इत्यादीनाम् हननयष्टिकया ताडनं भवति, तेन भवति अहतत्वम्। अतत्वं तद्वत् अनाहतत्वं किम्? अव्याहतिः। तो अव्याहतिः कथम्? असंगत्वात्, संगराहित्यात् असंगतिः। अकारलक्षितार्थौ इति सर्वस्वरतनमात्र रूपो अकारो बीजमुक्तः। अकारलक्षितार्थत्वात् अकार अनाहत इत्यस्मिन् अकारः अकार वर्तते, तेन अकारेण किं लक्ष्यते? असंगत्वम्। असंगत्वम्। अनाहत व्याहते संगः अकारलक्षितार्थो इति। अकारलक्षितार्थौ इति सर्वस्वरतनमात्र रूपो अकारो बीजमुक्तः। अकारः सर्वस्वरतनमात्र रूपो सर्वतनमात्रेषु
अकारम् आरभ्य अहकारपर्यन्तम् अकारस्य तत्र सातत्यं विद्यते। अचिनमात्रं बीजरूपम् आहत शिवः। तस्य चिद्रूप चिद्रूपावच्छिन्नत्वाद् आहतत्वम् आहतत्वम् आख्यते। अत्र ये स्पष्टं भवति। सर्वस्वरतन्मात्ररूपो अकारो बीजमुक्तः। किमर्थ कथं मुक्तः? अचिन्मात्रं बीजरूपम् आहत शिवः। जी स्वामी। आहत शिवः तत्र अनाहत इति प्रतियोगित्वेन तस्य चिद्रूपावच्छिन्नत्वाद् आहतत्वं। शिवस्य आहतत्वं किं? चिद्रूपावच्छ चिद्रूपावच्छिन्नत्वात् तत्र स्थानादि सङ्गत्वात्। यदि ये अव्याहतिः असङ्गः इति यत् पुरा प्रोक्तं तस्य असङ्गत्वं किम्? असङ्गत्वं भवति चिद्रूप अवच्छिन्नत्वात् आहतत्वम्। जी तद्विपरीतेन चिद्रूप अनवच्छिन्नत्वात् अनाहतत्वम्। तथ्येत इति सर्वत्र आनुषङ्गः। ये सर्वम् अस्य एवमेव ऊहा भवति। एतत् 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 श्रुततत्त्वपञ्चकम् इति शैव इति शेषः। अत्रैवं मन्त्रप्रयोगः शुद्धं अम् शुद्धतशिवायनद एतद् शुद्धतत्त्वपञ्चकम् इति शैव इति शेषः। जी। अत्र अयं मन्त्र अम् अनाहुत शिवाय नमः। अम् अनाहत शक्त्यै नमः। अम् आहत शिवाय क्षम् आहत शक्त्यै इत्यादि। इ- इति वेत्य चिन्मात्र शक्ति इच्छा ज्ञान क्रिया लक्षणत्वं तु समानमिति भावः। अत्र प्रथमं प्रणवेन पुरुषतत्त्वम् अपि ग्राह्यम्। पठामि स्वामिजनः। ओम् शो शोयरावलाश्चेति यथा शोम परमेष्ट्यात्मने वासुदेवाय नमः इत्यादि स्वरूप। शोयरावला अत्र भवति सङ्केतः। दिक् भवति। दिक् सो इत्यनेन परमेष्ट्यात्मने वासुदेवः सोम रूपाच्छादन विक्षेप और यकार रकार वकार लकार अनेन तेषां पञ्चानां ग्रहणं भवति। जी सों परमेष्ठ्यात्मने वासुदेवाय नमः रूपाच्छादन विक्षेपात्मकम् जी। स्वाधिष्ठान अधिष्ठान स्वधिष्ठान चित् स्वरूपस्याच्छादनम् अर्थांतर प्रत्ययश्चास्याः स्वभावो यथा शुक्तिकायामिति भावः। ननु शुद्धपञ्चकेऽपि समानम् एतदिति न इत्याह शुद्धपञ्चके तु इति। कुतो विक्षेप इति भावः? तत्र हेतुमाह तस्येश्वर रूपत्वाद् विद्यात्वत्वेन इति। विद्याचित् स्वरूपस्वभावः तद्योगत ईश्वर रूपाण्येतानि इत्यर्थः। चिन्मात्रस्यात् अचिन् चिन्मात्रस्यात् चिन्तयन्तृत्वम् इह विशेष इतीश्वर ग्रहणेन सूचितम्। विद्या ये विक्षेपः किमर्थं? स्वरूपाच्छादन विक्षेपात्मक। जी स्वामिचरण। स्वरूपस्य आच्छादनं यद्भवति विक्षेपः तद्भवति वासुदेवे स्वाधिष्ठान चित्स्वरूपस्य आच्छादनम् अर्थान्तरप्रत्ययश्च अस्याः स्वभावो यथा शुक्तिकायाम् इति रजतम् इति भावः। शुक्तिकायां यथा रजतभ्रमः भवति रजतभ्रमेण शुक्तिकायाः स्वरूपं यथा आच्छाद्यते तद्वत् परमेष्ठ्यात्मने श्रों परमेष्ठ्यात्मने वासुदेवे स्वरूपस्य विक्षेपात्मक भ्रमः भवति। यतो हि वासुदेवस्य पारमार्थिकं वास्तविकं स्वरूपं येन केनापि बोधकं न स्यात्। जी विक्षेपः कुतस्मात्? कुतो विक्षेपः? न शुद्धपञ्चके समानमेतदित्याह। शुद्धपञ्चके पंच शुद्ध तत्वे मम मते तु शुद्ध विद्यामारभ्य और शिव पर्यन्तं भवति शुद्ध पंचकम्। मायामारभ्य पुरुषमारभ्य माया पर्यन्तं भवति मिश्रम् और पृथ्वीमारभ्य
पुरुषपर्यन्तं भवति। नियतिम् आरभ्य मायापर्यन्तं भवति मिश्रं, पृथिवीम् आरभ्य और पुरुषपर्यन्तं भवति अशुद्धं। तत्र शुद्धपञ्चकेऽपि समानमेतदिति न इत्याह। शुद्धपञ्चके तु कुतो विक्षेपः? यदि शुद्धपञ्चकं तत्र स्वरूपाच्छादनादिविक्षेपः कुतस्मात्? तत्र हेतुम् आह तस्यैश्वर रूपत्वात् विद्यावत्वेन तस्य ईश्वर रूपत्वात्। शुद्धपञ्चके ईश्वर रूपत्वात् विद्यावत्वे विद्याचित स्वरूप स्वभावः तद्योगतः ईश्वर रूपाणि एतानि इत्यर्थः। चिन्मात्रस्य अचित नियन्त्रित्वं यः विशेष इति ईश्वरग्रहेणेन सूचितम्। चिन्मात्रस्य अचित नियन्त्रत्वं न नियन्ता नियामकः। तथापि जडभूतानां तथा हि जड़भूतानां प्रतिष्ठा जीवदाश्रय। जी जी समझणेयम् आसीत् तत्र ईश्वर प्रत्यभिज्ञा। चिन्मात्रस्य चिन्नियन्त्रित्वं विशेष इति ईश्वरग्रहेणेन सूचितम्। तस्य ईश्वरस्य रूपत्वाद् विद्यावत्वेन विक्षेपः। रोगणम् जी समझा। तो ईश्वरः स्वरूपम् आच्छाद्य विक्षेपशक्तिम्, अत्र विक्षेपशक्तिः इति इत्यवशक्तिरेव ताम् आसाद्य। अन्यथा तु शैवागमिकेषु तिरोधानशक्तिः पृथक् गण्यते। तिरोधानशक्तिम् आसाद्य ईश्वरः स्वरूपम् आच्छाद्य विद्याभावं प्राप्नोति। विद्याचित् स्वरूपस्वभावः तद्योगतः ईश्वररूपाणि एतानि इत्यर्थः। चिन्मात्रस्य अचितनियन्त्रित्वं चिन्मात्रस्य अचिन्नियन्त्रित्वं विशेष इति ईश्वरग्रहणेन सूचितम्। ईश्वर इति पदस्य किमर्थम् अत्र ग्रहणं भवेत्? तत्र चिन्मात्रस्य अचिन्नियन्त्रत्वं। चिदीश्वरः अचित् तत्र मायाधस्तनीयानां नियामकः भवति। अत एव अत्र ईश्वरः इति गृहीतम् इति पदं प्रयुक्तम्। अत्र शङ्का क्रियते, ननु मायादीनामपि नियन्ता असौ सत्यं? ईश्वरः यद्भवता उच्यते चिन्मात्रस्य अचितनियन्त्रत्वं, तो मायायाः अपि नियन्त्रत्वम् ईश्वरस्य भवति इति प्रसिद्धम्। मायायाः और मायाधस्तनीयानामपि सत्यं, किन्तु जीव चिदेषाम् अधिष्ठानम् इत्यभिप्रायेण आह मायादिकं तु इति। तत्र मायादिषु किं वैशिष्ट्यम् इति श्वः अध्येष्यामः। ओम नमो हम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानन्दरूपाय शिवाय परमात्मने ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानन्दघनस्वात्मा परमार्था भवात्। हरि नारायण नारायण प्रणाम स्वामी जी। नारायण।